हंसस्रसोहम अस्कप्रेम असक्षमलवर्यं असोम साक्षमलवर्यं सह स्वरूप निरूपण हेतवे स्वब्रवे श्री अन्नपूर्णांबा सहिता श्री अमृतानंदनादा श्री गुरु श्री पादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः हंसस्रसोहम अस्कप्रेम असक्षमलवर्यं असोम साक्षमलवर्यं सह स्वरूप निरूपण हेतवे स्वगुरुवे श्री अन्नपूर्णांबा सहिता श्री अमृतानंदनादा श्री गुरु श्री पादुकां पूजयामि तर्पयामि नमः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अजानन् पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। हरि ओम। आशम्या ऐं अन्तर्वाय स्वाहा क्लीं यरत्नाय स्वाहा सौः सर्वतत्वाय स्वाहा ऐं क्लीं सौः सर्वभूतेभ्यः स्वाहा। उत्तिष्ठन्तु भूतपिशाचायेते भूमिभारकाः एतेषाम् अविरोधेन ब्रह्मकर्म समारभे। ॐ भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। मम उपाता संस्था श्री गुरुदीक्षे द्वारा श्री परमेश्वरी प्रीतिदं सुबे शोभनमुहूर्ते श्री विष्णु महाराज्ञे आद्य ब्रह्मा द्वितीय पराते श्वेतवराह कल्पे वैवश्यकमनन्तरे कलियुगे प्रथमकाले जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणभागे श्रीशैले ईशान्यप्रदेशे गंगा गोदावरीयोर्मध्यप्रदेशे श्रीदेवी पुण्यक्षेत्रमध्ये मम गुरुशरणसन्निधौ अस्मिन् वर्तमान व्यावहारिक प्रथमानन्दनाम संवत्सरे दक्षिणायने उत्तरायणे हेमंत ऋतुः पुष्यमासे शुक्लपक्षे तिथ्यौ दशमी तिथ्यौ वासरः भौमनवासरिक्तायां शुभनक्षत्रशुभयोग शुभकरणय वङ्गनविशिष्टविशिष्टायाम् अस्यां तिथौ श्री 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 सहस्राक्षी राजराजेश्वरी ब्रह्मविद्या ललिता महात्रिपुरसुन्दरी परवट्टारिकाम्बा प्रीत्यर्थं श्री सिद्धलक्ष्मी समेता श्री वल्लभ श्री महागणाधि प्रीत्यर्थं श्री कामाख्या देवी प्रीत्यर्थं सद्गुरुकटाक्ष सिद्ध्यर्थं लोककल्याणार्थं श्रीमान् गोत्रः हरितसगोत्रो भुवस्य अमृतानन्दनादा सर्वनामधेयस्य मम गुरुदेवस्य धर्मपत्न्यामधेयस्य श्रीमत्याः हरितसगोत्रवती अन्नपूर्णाम्बा नामदेवती सम्पूर्णारोग्यफलसिद्ध्यर्थं शिष्यकुटुम्बानां मित्रकुटुम्बानां सहकुटुम्बस्य क्षेमस्थैर्यवीरविज अभय आयुरारोग्यमैश्वर्यादिसिद्ध्यर्थं धर्मार्थकामोक्षचतुर्विधफलपुरुषादिसिद्ध्यर्थं भक्तिज्ञानवैराग्योरिसराचरिकोटिनां श्रीललितादेवी आलय प्राङ्गणेन नववर्णपूजां करिष्ये। कृष्ण क एलहरीं असकलहरीं सकलहरीं नमः। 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 क
ए इलाह्रीं असकलह्रीं सकलह्रीं नमः ए इलाह्रीं असकलह्रीं सकलह्रीं नमः ए इलाह्रीं असकलह्रीं सकलह्रीं नमः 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 इलाह्रीं त्रिपुरसुन्दरी विद्महे असकलह्रीं कीटकामिनी धीमहि सकलह्रीं तन्नो क्लीन्ये प्रचोदयात् राम ह्रीं ह्रूं सः मार्ताण्डभैरवाय प्रकाशशक्तिसहिताय स्वाहा राम ह्रीं ह्रूं सः मार्ताण्डभैरवाय प्रकाशशक्तिसहिताय स्वाहा राम ह्रीं ह्रूं सः मार्ताण्डभैरवाय प्रकाशशक्तिसहिताय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजन्मे वशमानाय स्वाहा इलाह्रीं त्रिपुरसुन्दरी विद्महे सकलह्रीं कीटकामिनी धीमहि सकलह्रीं तन्नो क्लीन्ये प्रचोदयात् ऐं ह्रीं श्रीं रक्तद्वादशक्तियुक्तां द्विवनादाय नमः ओम ह्रीं श्रीं आं ह्रीं क्रों यं ब्रं लं वं शं सं सं हं ओम हं सस्सोहं सोहं सशिवः श्रीचक्रस्य श्रीललिताः मम प्राणाः इह प्राणाः मुञ्जीमहे स्थिताः मम सर्वेन्द्रियाणि वग्मनः चक्षुश्रोत्रजिह्वाग्राणं वक्पानि पादपायोपस्थलिङ्गानि इह वागस्मिन् श्रीचक्र अस्मिन् प्रतिमायं सुखं चिरं तिष्ठतु स्वाहा ओम असनीते पुनरश्नु चक्षुः पुनः प्राणमहनो देहि भोगं जपत्सेन सूर्यमुच्यते मनुमते मृडयाः स्वस्ति अमृतमय प्राणः अमृतमापः प्राणनेवायतस्थानमुपपयेते प्राणप्रतिष्ठापनमुहूर्तो सुमुहूर्तोऽस्तु ऐं ह्रीं श्रीं अमृताबोधनिधये नमः ऐं ह्रीं श्रीं रत्नदीपाय नमः ऐं ह्रीं श्रीं नानावृक्षमहोद्यानाय नमः ऐं ह्रीं श्रीं कल्पवृक्षवाटिकाय नमः ऐं ह्रीं श्रीं संतानवाटिकाय नमः ऐं ह्रीं श्रीं हरिचन्दनवाटिकाय नमः ऐं ह्रीं श्रीं मंदारवाटिकाय नमः ऐं ह्रीं श्रीं पारिजातवाटिकाय नमः ऐं ह्रीं श्रीं कदम्बवाटिकाय नमः ऐं ह्रीं श्रीं पुष्यरागरत्नप्राकाराय नमः ऐं ह्रीं श्रीं पद्मरागरत्नप्राकाराय नमः ऐं ह्रीं श्रीं गोमेदरत्नप्राकाराय नमः ऐं ह्रीं श्रीं वज्ररत्नप्राकाराय नमः ऐं ह्रीं श्रीं वैडूर्यरत्नप्राकाराय नमः ऐं ह्रीं श्रीं इंद्रनीलरत्नप्राकाराय नमः ऐं ह्रीं श्रीं मुक्तारत्नप्राकाराय नमः ऐं ह्रीं श्रीं मरकतरत्नप्राकाराय नमः ऐं ह्रीं श्रीं विदुमरत्नप्राकाराय नमः ऐं ह्रीं श्रीं माणिक्यमण्डपाय नमः ऐं ह्रीं श्रीं सहस्त्रसम्भमण्डपाय नमः ऐं ह्रीं श्रीं अमृतावापिकाय नमः ऐं ह्रीं श्रीं आनन्दवापिकाय नमः ऐं ह्रीं श्रीं विमर्शवापिकाय नमः ऐं ह्रीं श्रीं बालातपोद्गाराय नमः ऐं ह्रीं श्रीं चन्द्रकोद्गाराय नमः ऐं ह्रीं
श्रीं महाशृङ्गारपरिगाय नमः ऐं ह्रीं श्रीं महापद्माटिभ्ये नमः ऐं ह्रीं श्रीं चिन्तामणिमयगृहराजाय नमः ऐं ह्रीं श्रीं पूर्वाम्नायमय पूर्वद्वाराय नमः ऐं ह्रीं श्रीं दक्षिणाम्नायमय दक्षिणद्वाराय नमः ऐं ह्रीं श्रीं पश्चिमाम्नायमय पश्चिमद्वाराय नमः ऐं ह्रीं श्रीं उत्तराम्नायमय उत्तरद्वाराय नमः ऐं ह्रीं श्रीं रत्नप्रदीपवलयाय नमः ऐं ह्रीं श्रीं मणिमय महासिंहासनाय नमः ऐं ह्रीं श्रीं ब्रह्ममैकमञ्चपादाय नमः ऐं ह्रीं श्रीं विष्णुमैकमञ्चपादाय नमः ऐं ह्रीं श्रीं रुद्रमैकपञ्चपादाय नमः ऐं ह्रीं श्रीं ईश्वरमैकमञ्चपादाय नमः ऐं ह्रीं श्रीं सदाशिवमञ्चफलकाय नमः ऐं ह्रीं श्रीं हंसतूलितल्पाय नमः ऐं ह्रीं श्रीं हंसतूलकमहोपदानाय नमः ऐं ह्रीं श्रीं कौसुम्बस्तस्तरणाय नमः ऐं ह्रीं श्रीं महावितकाय नमः ऐं ह्रीं श्रीं महामायायवनिकाय नमः ऐं ह्रीं श्रीं कएलहरीं असकहरीं सकलहरीं नमः ऐं ह्रीं श्रीं कएलहरीं नमः ऐं ह्रीं श्रीं असकहलहरीं नमः ऐं ह्रीं श्रीं सकलहरीं नमः विरजाहोम अपसर्पन्त ते बोता है बोता भूम संसदा ते बोता ते नश्यस्व शिवान्यः ऐं ह्रीं श्रीं अमां सौः नमः ऐं ह्रीं श्रीं मध्यमाभ्यां नमः ऐं ह्रीं श्रीं आम अनामिकाभ्यां नमः ऐं ह्रीं श्रीं सौः कनिष्ठाभ्यां नमः ऐं ह्रीं श्रीं अंगुष्ठाभ्यां नमः ऐं ह्रीं श्रीं तर्जनीभ्यां नमः ऐं ह्रीं श्रीं सौः करतलकरपुष्ठाभ्यां नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः महात्रिपुरसुन्दरी आत्मानं रक्ष रक्ष ऐं ह्रीं श्रीं ह्रीं क्लीं सौः देवी आत्मासनाय नमः ऐं ह्रीं श्रीं ऐं अक्लीं असौः श्रीचक्रासनाय नमः ऐं ह्रीं श्रीं ऐं असैं असक्लीं असौः सर्वमन्त्रासनाय नमः ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं साध्यसिद्धासनाय नमः ऐं ह्रीं श्रीं ह्रीं श्रीं सौः नमः ऐं ह्रीं श्रीं ऐं हृदयाय नमः ऐं हृदयाय नमः ऐं ह्रीं श्रीं क्लीं सरसे स्वाहा ऐं ह्रीं श्रीं सौः शिखाय वषटु ऐं ह्रीं श्रीं सौः कवचाय हुं ऐं ह्रीं श्रीं सौः नेत्रत्रयाय नेत्रत्रयाय वषटु ऐं ह्रीं श्रीं ऐं अस्त्राय पटु इति दिग्बन्धः ऐं ह्रीं श्रीं अम्मां इन्ने ॐ रुद्रुं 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 ऐं ऐं ॐ औं अं अहं ब्लूं वशी वाग्देवतायै नमः ऐं ह्रीं श्रीं खं खं गं गं नं क्लीं कामेश्वरी वाग्देवतायै नमः ऐं ह्रीं श्रीं चं चं छं छं ञं निम्लिनी वाग्दे मोदिन्यै नमः वाग्देवतायै नमः ऐं ह्रीं श्रीं टं टं ढं ढं नं न्युलिं विमला वाग्देवतायै नमः ऐं ह्रीं श्रीं तं तं धं धं नं झुमरीं अरुणा वाग्देवतायै नमः ऐं ह्रीं श्रीं पं पं भं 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 हस्क्लीं जैनी वाग्देवतायै नमः ऐं ह्रीं श्रीं यं रं लं वं झुमरीं सर्वेश्वरी वाग्देवतायै नमः ऐं ह्रीं श्रीं क्षं क्षं सं हं लं क्षं ज्वरीं कौलिनी वाग्देवतायै नमः ऐं ह्रीं श्रीं अस्त्रैं असक्लीं असरसौः ह्रीं हसकलरीं सकलरीं गणेशगणचयोगिनी राशिरूपिणी देवीं मन्त्रमयीं नौमि मातृकापीठरूपिणी
त्रिकोण षट्कोण चतुरस्रम् सामानार्थ्य विधि सामानार्थमृताय नमः क्षीरबिंदो निक्षिप्त्वा ऐं ह्रीं श्रीं कैलह्रीं हृदयाय नमः हृदयशक्तिश्रीपादिकां पूजयामि पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं शिरसे स्वाहा शिरशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं शिखाय वषटो शक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं कैलह्रीं कवचाय कवचशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं नेत्रत्रयाय वषटो नेत्रशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं अस्त्राय पटास्त्रशक्तिश्रीपादिकां पूजयामि नमः भूर्भुवः स्वः ओम् इति दिग्बन्धः योनिमुद्रां प्रदर्शयामि त इलहरीं असकलह्रीं सकलह्रीं नमः आत्मानं पूजाद्रव्याणि सर्वं सम्प्रोक्ष्य विशेषाध्यविधि बिंदु त्रिकोण षट्कोण चतुरस्रम् मत्सुन्द्रां प्रदर्शयामि योनिदां प्रदर्शयामि ऐं ह्रीं श्रीं कैलह्रीं नमः ऐं ह्रीं श्रीं हसकलह्रीं नमः ऐं ह्रीं श्रीं सकलह्रीं नमः ऐं ह्रीं श्रीं कैलह्रीं हृदयाय नमः हृदयशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं शिरसे स्वाहा शिरशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं शिखाय वषटो शक्तिश्रीपादिकां पूजयामि नमः कैलह्रीं कवचाय कवचशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं नेत्रत्रयाय वषटो नेत्रशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं अस्त्राय पटास्त्रशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं कैलह्रीं हृदयाय नमः हृदयशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं शिरसे स्वाहा शिरशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं शिखाय वषटो शक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं कैलह्रीं कवचाय कवचशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं हसकलह्रीं नेत्रत्रयाय वषटो नेत्रशक्तिश्रीपादिकां पूजयामि नमः ऐं ह्रीं श्रीं सकलह्रीं अस्त्राय अस्त्रशक्तिश्रीपादिकां पूजयामि तर्पयामि नमः भूर्भुवः स्वः ओम् इति दिग्बन्धः ऐं ह्रीं श्रीं ऐं अग्निमण्डलाय धर्मप्रदसकलात्मने श्रीमहात्रिपुरसुन्दर्याः विशेषार्घपात्र आधाराय नमः ऐं ह्रीं श्रीं अग्निं दूतं वृणेमरे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतीं रां ह्रीं भ्रूं ह्रैं ग्रौं ह्रः रमर्वर्यं अग्निमण्डलाय नमः अग्निम् आवाहयामि ऐं ह्रीं श्रीं यं धूम
ब्राह्से नमः ऐं ह्रीं श्रीं ब्रह्मोष्माय नमः ऐं ह्रीं श्रीं लं ज्वलिन्ये नमः ऐं ह्रीं श्रीं वं ज्वालिन्ये नमः ऐं ह्रीं श्रीं सं विष्णुलिङ्गिन्ये नमः ऐं ह्रीं श्रीं सं सुश्रिये नमः ऐं ह्रीं श्रीं सं स्वरूपाय नमः ऐं ह्रीं श्रीं हं कपिलाय नमः ऐं ह्रीं श्रीं लं हविवाहाय नमः ऐं ह्रीं श्रीं शं कविवाहाय नमः पूर्णाय नमः ऐं ह्रीं श्रीं पूर्णाम् अमृता मानदाय नमः ब्रह्मकलावाहनम् ऐं ह्रीं श्रीं सृष्टिये नमः ऐं ह्रीं श्रीं बुद्ध्ये नमः ऐं ह्रीं श्रीं स्मृत्ये नमः ऐं ह्रीं श्रीं मेधाय नमः ऐं ह्रीं श्रीं शान्तिये नमः ऐं ह्रीं श्रीं लक्ष्मीये नमः ऐं ह्रीं श्रीं नृत्ये नमः ऐं ह्रीं श्रीं स्थिराय नमः ऐं ह्रीं श्रीं सिद्धिये नमः ऐं ह्रीं श्रीं सिद्धिये नमः विष्णुकलावाहनम् ऐं ह्रीं श्रीं जराय नमः ऐं ह्रीं श्रीं पाणिन्ये नमः ऐं ह्रीं श्रीं शान्तिये नमः ऐं ह्रीं श्रीं ईश्वर्ये नमः ऐं ह्रीं श्रीं गद्ये नमः ऐं ह्रीं श्रीं कामिकाय नमः ऐं ह्रीं श्रीं वरदाय नमः ऐं ह्रीं श्रीं लालिन्ये नमः ऐं ह्रीं श्रीं प्रीत्ये नमः ऐं ह्रीं श्रीं दीर्घाय नमः रुद्रकलावाहनम् ऐं ह्रीं श्रीं दीक्षाय नमः ऐं ह्रीं श्रीं रौद्रिये नमः ऐं ह्रीं श्रीं भयाय नमः ऐं ह्रीं श्रीं निद्राय नमः ऐं ह्रीं श्रीं तन्द्रिये नमः ऐं ह्रीं श्रीं शुदाय नमः ऐं ह्रीं श्रीं ज्योतिन्ये नमः ऐं ह्रीं श्रीं प्रियाय नमः ऐं ह्रीं श्रीं ऊर्गाय नमः ऐं ह्रीं श्रीं मृत्युवे नमः ऐं ह्रीं ईश्वरकलावाहनम् ऐं ह्रीं श्रीं श्वेताय नमः ऐं ह्रीं श्रीं श्वेताय नमः ऐं ह्रीं श्रीं अरुणाय नमः ऐं ह्रीं श्रीं असिताय नमः सदाशिवकलावाहनम् ऐं ह्रीं श्रीं निवृष्टे नमः ऐं ह्रीं श्रीं प्रतिष्ठाय नमः ऐं ह्रीं श्रीं विद्याय नमः ऐं ह्रीं श्रीं शान्तिये नमः ऐं ह्रीं श्रीं इलिकाय नमः ऐं ह्रीं श्रीं दीपकाय नमः ऐं ह्रीं श्रीं तेजिकाय नमः ऐं ह्रीं श्रीं मोचिकाय नमः ऐं ह्रीं श्रीं पराय नमः ऐं ह्रीं श्रीं सूक्ष्माय नमः ऐं ह्रीं श्रीं सूक्ष्मामृताय नमः ऐं ह्रीं श्रीं ज्ञानाय नमः ऐं ह्रीं श्रीं ज्ञानामृताय नमः ऐं ह्रीं श्रीं अव्यय्ये नमः ऐं ह्रीं श्रीं व्यापिन्ये नमः ऐं ह्रीं श्रीं व्योमरूपाय नमः ऐं ह्रीं श्रीं हगुं सत्सुजिषत् अन्तरिक्षाविता वेदिषत् सद्रोमा वेदिषत् अद्दिदुरोनशत् वृषद्वृता सद्भ्रोमा सदज्झा गोजा वृतजा अत्रिजा बृहद् ब्रह्मा नमः ऐं ह्रीं श्रीं प्रतिविष्णु समस्ते वीरिणां मृगो न भीमकुचोरगिरिष्टति यस्योतिक्रवे विक्रमेषु अतिक्षयन्ति भुवनान् विश्वा नमः ऐं ह्रीं श्रीं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यामृतां नमः ऐं ह्रीं श्रीं तद्विष्णो परमं पदकं सदा पश्यन्ति सूरिणः दिवेव चक्षुरादरं तद्विप्रण्यवो जगृहं से सविन्दते विष्णुर्योत्परं पदं नमः ऐं ह्रीं श्रीं विष्णुर्योनि कल्पतुष्टरूपाणि पिगुंसतो असिञ्च प्रजापते दाता गर्भं ददातु ते गर्भं देहि सिनेवाले गर्भं देहि सरस्वतीं गर्भं देहि अश्विनौ ददौ वादत्ता पुष्करस्रजा नमः ऐं ह्रीं श्रीं क ए लहरीं असकलहरीं सकलहरीं श्रीदेवीं आवाहयामि ऐं ह्रीं श्रीं अखण्डैकरसानन्दकरे परे ऐं ह्रीं श्रीं कैलहरीं सकलहरीं सकलहरीं नमः ऐं ऐं ह्रीं श्रीं अखण्डैकरसानन्दकरे परसदात्मने स्वच्छन्दस्वरनायके मातृनिधेहि अकुलनायके नमः ऐं ह्रीं श्रीं अकलामृतकार शुद्धज्ञानकरे परे अमृतत्वनिधे अस्मिन् वस्मिनि खिन्नरूपिणे नमः ऐं ह्रीं श्रीं तद्रूपिणी एकरत्नं कृत्वा हि तत्त्वरूपाणि भूत्वा मृतकारमयि चित्रणं कुरु नमः ऐं ह्रीं श्रीं ऐं ब्लूं जें ब्लूं ब्लूं सः अमृते अमृतोद्भवे अमृतेश्वरि अमृतवर्षिणि अमृतं श्रावय श्रावय स्वाहा ऐं ह्रीं श्रीं ऐं वद वद वाक्वादिनि ऐं क्लीं क्लीं क्लीन्ये क्लेदिनि क्लेदय क्लेदय महाक्षोभं कुरु कुरु क्लीं सौः मोक्षं कुरु कुरु सौः असौः सहौः नमः ऐं ह्रीं श्रीं आर्द्रं जलति ज्योतिरास्मि ज्योतिज्वलति ब्रह्माहमस्मि
योऽहमस्मि ब्रह्मास्मि अहमस्मि ब्रह्मास्मि अहमेव मां जुहोमि स्वाहा। ऐं ह्रीं श्रीं आद्रं ज्वलते ज्योतिरास्मि ज्योतिज्वलते ब्रह्मास्मि योऽहमस्मि ब्रह्मास्मि अहमस्मि ब्रह्मास्मि अहमेव मां जुहोमि स्वाहा। पृच्छक्ना अंतशिष्णा पद्मवेपेतना कुशलां मोहन्धकार्य परिपन्दिनीं सविदग्निं शिवदीपज्योतिं आदिपरां चिद्रूपिणीं इलहरीं आसकाहलहरीं सकलाहरीं ह्रीं श्रीं सौः श्रीललितामृतचैतन्यमूर्तिं कल्पयामि नमः। ऐं ह्रीं श्रीं अस्रैं असक्लीं अस्रसौ नमः। महापद्मवनस्ते कारणान्दगृहे सर्वभूतायिते माता एहे परमेश्वरी। बिन्दुचक्रे श्री महाकामेश्वरंकेया श्री आनन्दवीर्यं भर्जयतीम् आवाहयामि। श्रीदेवी पूज्यात श्रीचक्रगत सर्ववर्णदेवतान् आवाहयामि। सर्वतो भद्रमण्डलागत श्री महाकाली महालक्ष्मी महासरस्वती समिष्ट स्वरूपिणी श्री दुर्गा चंडिका बाला सहित सकल आयुधान देवतान आवाहयामि। आदित्य नवग्रहान् आवाहयामि। चंद्रादित्य देवतान आवाहयामि। इंद्रादि लोकपालकान् आवाहयामि। दिव्य सिद्धमान गुरुन् आवाहयामि। समस्त देश काल प्राणिगति चैतन्यान् आवाहयामि। यक्षिणी किन्नर सिद्ध गंधर्व अप्सरसा सर्व सत्वगुण प्रदान आवाहयामि। चतुष्षष्टिकोटिनी योगगणान् आवाहयामि। शृंगार कामलील संगीत नाट्य वीर गुरुश्री प्रदान आवाहयामि। आवाहिता भव संस्थापिता भव सन्निधापिता भव सन्निरुद्धा भव सम्मुखी भव अवकुपिता भव सुप्रीता भव सुप्रसन्ना भव वरदा भव प्रसीद प्रसीद। आवाहितेभ्यो सर्वशाक्तेभ्यो सर्वपूजार्थं गन्ध अक्षिता पुष्पम्। ऐं ह्रीं श्रीं ललितायै पादयोः पाद्यं समर्पयामि कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै आवरणोपकरणं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै सुगन्धतैलभ्यगणम्। ऐं ह्रीं श्रीं ललितायै मज्जनशालाप्रवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै मज्जनशालमण्डपमणिपीठोपवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै दिव्यस्नानयोजनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै इष्टोदकस्नानं कल्पयामि नमः। मोहिष्टो मया भुवस्थानभूते तथागन महेरणाय सप्तशे यो वदमोरथः तस्य वाजे वेदनः सदीरिव मादरः तस्मा अरङ्गमामवो यक्षक्षयाय जन्मत आपो जनताञ्जनः शुद्धोदकस्नानं समर्पयामि। आप्यायस्य समेतुते विश्वतः सोमविष्णुयं भवावाजत्तसङ्गते क्षीरेण स्नपयामि। ॐ दरिद्रावरणो अकारिशं विष्णोरस्तस्य वाञ्जिनः सुरभिनो मुखाकरते प्रण आयुपुंशिदार्शत् ददनान् स्नपयामि। ॐ सुक्रमसि तेजोसि तेजोसि देवो वस्तवितं पुनः मच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिः आद्येन स्नपयामि। ॐ मधुवातानुदायते मधुक्षरन्ति सिन्धवः मात्रेण सन्गोदसि मधुनक्तं रोससि मधुमत्पार्थिवमृजः मधुद्योरस्तु न प्रीता मधुमानो वनस्पति मधुमाहुम् अस्तु सूर्यः मात्रीर्गावो भवन्तु न मधु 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 मधुना स्नपयामि। ॐ या मलिनी या फलाः या
स्वातुर्भुवस्य दिव्याय जन्मने स्वातुरिन्द्राय सुभवेतु नाम्ने स्वातुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाहुमदाप्यः सक्करया स्नपयामि। ॐ या मलिनी या फलाः या पुष्पा या च पुष्पिणी बृहस्पतिप्रसुदास्तानो युजस्तव कुंभसः फलोदकेन स्नपयामि। ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गन्धोदकस्नानं समर्पयामि। अमृताभिषेकवस्तु हिरण्याभिषेकवस्तु स्वर्णाभिषेकवस्तु दिव्यमङ्गलाभिषेकवस्तु महाभिषेकवस्तु। ॐ शान्ति शान्ति शान्तिः। ललिताये कनककलशच्युत सकलतीर्थाभिषेकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये दौत्रवस्त्र परिमार्जनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये अरणदुक्कुलपरिधानं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये अरणकुचोत्तरीयकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये आलेपमण्डपप्रवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये आलेपमण्डपमणिपीठोपवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये चन्दनानगर कुङ्कुम सतुमृगमदन कर्पूर कस्तूरि गोरोचनादि दिव्यगन्ध सर्वावेन विलेपनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये केशपरस्य कालाग्रधूपम् केशपरस्य कालाग्रधूपं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये मल्लिका मालती जाति चंपका शोका शतपत्र पूगा कुल्हार पुन्नागा सर्वार्थ कुशमालां कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये भूषणमण्डपप्रवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये भोजनमण्डपमणिपीठोपवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये नवमणिमकुटं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये चन्द्रशशकां कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये सीमन्तसिन्दूरं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये तिलकरत्नं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये कालाञ्जनेयं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये ऐं ह्रीं श्रीं ललिताये पाणियुगलं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये मणिकुण्डलयुगलं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये कालाञ्जनेयं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये पालियुगलं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये मणिकुण्डलयुगलं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये नासाभरणं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये अधरयावकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये प्रथमभूषणं कल्पयामि। प्रथमभूषणं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये कनकचित्ताकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये पदकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये महापदकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये मुक्तावलयं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये एकवलयं कल्पयामि नमः। ऐं ह्रीं श्रीं ललिताये केयूरयुगलचतुष्टयं
चतुष्टं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै ऐं ह्रीं श्रीं ललितायै वलयावलिं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै ऊर्मिकावलिं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै काञ्चीरामं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै कटिसूत्रं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै सौभाग्यवर्णं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै पादकटकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै रत्ननूपुरं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै पादाङ्गुलीयकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै एककरे पासं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै अन्यकरे अङ्कुशं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै इतरकरे पुण्ड्रेक्षुचापरं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै अपरकरे पुण्ड्रेक्षुबाणं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै श्रीमाणिक्यपादिके कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै श्वशमानवेशाभिरादेवताभिः सह महाचक्रादिरोहणं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै कामेश्वराङ्गपर्योपवेशनं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै अमृतचषकां कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै आचमनीयं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै कर्पूरवीटिकां कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै मङ्गलारित्यकं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै आनन्दोल्लासविलासहासं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै चित्रं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै चामरम् ऐं ह्रीं श्रीं ललितायै दर्पणं दर्शयामि। ऐं ह्रीं श्रीं ललितायै तालोक्तं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै गन्धं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै पुष्पं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै धूपं कल्पयामि नमः। ऐं ह्रीं श्रीं ललितायै चित्कारानन्ददीपं दर्शयामि। ऐं ह्रीं श्रीं ललितायै नैवेद्यम् ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरं देवसहितप्रसवाम् अमृतमस्तु अमृतोपस्तरणमसे सत्यं त्वरितेन प्रशिञ्चामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा। मध्ये मध्ये अमृतपानीयं समर्पयामि। श्री सहस्राक्षी राजराजेश्वरी ब्रह्मविद्याललिता महात्रिपुरसुन्दरी परभट्टारिकाम्बा प्रीत्यर्थं नैवेद्यं निवेदयामि। नैवेद्यनिरन्तरम् उत्तराभोष्टं समर्पयामि। हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे सिद्धाचमनीं समर्पयामि। नैवेद्यनिरन्तरम् उत्तराभोष्टं समर्पयामि। ऐं ह्रीं श्रीं ललितायै द्रां द्रीं क्लीं ब्लूं सः क्रों हस्तप्रें
असौ ऐं अश्रीं असक्लीं असरसौ दशमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ललितायै क एलहरीं असकहरीं सकलहरीं ललिता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं हृदयाय नमः। ऐं ह्रीं श्रीं कैलहरीं सकलहरीं शिरसे स्वाहा शिरशक्ति श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सकलहरीं शिखाय वषटो शक्ति श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं कवचाय कवचशक्ति श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सकलहरीं नेत्रत्रयाय वषटो नेत्रशक्ति श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सकलहरीं अस्त्राय पटु अस्त्रशक्ति श्रीपादिकां पूजयामि तर्पयामि नमः। भूर्भुवः सुवः ॐ इति दिग्बन्धः। ऐं ह्रीं श्रीं आं ऐं सकलह्रीं नित्यक्लिन्ने मदद्रवे सौ आं कामेश्वरी नित्यां श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं आं ऐं भगभुगे भगिनी भगोदरे भगमाले भगवहे भगगृहे भगयोये भगनिपातिने सर्वभगवशङ्करि भगरूपे नित्यक्लिन्ने भगस्वरूपे सभाहि भगनीये अनयावराधे रेदे सुरेते भगक्लिन्ने क्लिन्नद्रवे क्लेदय द्रावय अमोघं भगविच्चक्षुभक्षोभय सर्वसर्वात् भगेश्वरी ऐं ब्लूं जें ब्लूं भीं ब्लूं ॐ ब्लूं हें ब्लूं हें क्लिन्ने सर्वाणि भगनीये वसमाने ह्रीं हरा ब्लीं ह्रीं आं भगमालिनी नित्यां श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं ॐ ह्रीं नित्यक्लिने मदद्रवे स्वाहा ऐं नित्यक्लिना नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं ॐ क्रों ब्रों क्रों द्रौं च्रौं च्रौं स्वाहा ऐं वेरुण्डा नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ॐ ह्रीं वह्निवासिन्ये नमः। ॐ वह्निवासिनी नित्यां श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लिन्ने ऐं क्रों नित्यमदद्रवे ह्रीं ॐ महावज्रेश्वरी श्रीपादिका नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं शिवदूत्ये नमः। ॐ शिवदूते नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ॐ ह्रीं प्रें श्रूं क्रों चक्षुस् ह्रीं ह्रूं क्षें ह्रीं पट् ह्रूं हरिता नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं अलूं ऐं क्लीं सौ अलुं कुलसुन्दरे नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं अलूं असकलरडीं असकलरडौ अलूं नित्या नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं ह्रीं प्रें श्रूं क्रों आं क्लीं ऐं ब्रूं नित्यमदद्रवे ह्रीं प्रें ह्रीं ऐं नीलपताका नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ॐ ऐं विजया नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सौः ॐ सर्वमङ्गला नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ॐ नमो भगवती ज्वालामालिनी देवदेवी सर्वभूत सहंकारिके जातवेदसी ज्वलन्ति ज्वल ज्वल प्रज्वल प्रज्वल ह्रां ह्रीं ह्रूं र र र र र र र र ज्वालामालिनी हुं फट् स्वाहा। ॐ ज्वालामालिनी नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं श्रों चित्रा नित्या श्रीपादिकां पूजयामि तर्पयामि नमः। क एलहरीं असकालहरीं सकलहरीं अहं षोडशी महानित्या श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं सकलहरीं सकलहरीं दिव्यो गुरुभ्यो नमः। ऐं ह्रीं श्रीं कैलहरीं सकलहरीं सकलहरीं सिद्धौ गुरुभ्यो नमः। ऐं ह्रीं श्रीं कैलहरीं सकलहरीं सकलहरीं मानव गुरुभ्यो नमः। ऐं ह्रीं श्रीं ऐं क्लीं स्वाहं ससदसोऽहं हस्तप्रेम अकक्षमलवर्यं असं सहक्षमलवर्यं सहोः स्वरूपनिरूपणहेतवे स्वगुरवे श्री अन्नपूर्णाम्बा सहिता श्री अमृतानन्दनादा श्री गुरुश्रीपादिकां पूजयामि तर्पयामि नमः।
ऐं ह्रीं श्रीं ऐं क्लीं सौः हंसशिरस्सौः हंसकपरेम् अकक्षमलवर्यम् असौं सहक्षमलवर्यं सः स्वरूपनिरूपणहेतवे सुगुरुवे श्रीर्णपूर्णाम्बा सहिता श्रीमृतानन्दनादा श्रीगुरुश्रीपादकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं श्रीं सनत्कुमारा बाला त्रिपुरसुन्दरी दिव्यं गुरुमण्डला श्रीपादिकां पूजयामि तर्पयामि नमः। श्रीं गुरुदत्ता सुप्रकाशानंद सहित विमशामलाग्नि सति गुरुमंडला श्रीपादिकां पूजयामि तर्पयामि नमः। श्रीं अन्नपूर्णाम्बा सहित अमृतानंदनादा मानव गुरुमंडला श्रीपादिकां पूजयामि तर्पयामि नमः। गणपतिये वरवरदा सर्वजनमे वशमानये स्वाहा। श्री श्रीपत्यादि सिद्धलक्ष्मी समेत श्री वल्लभ श्री महागणाधिपति श्रीपादिकां पूजयामि तर्पयामि नमः। ह्रीं ऋणिसूर्यादित्य वशाचार्य पद्मिनी सहित श्री सूर्यनारायण स्वामिने नमः। आदित्यनां गृहेभ्यो श्रीपादिकां पूजयामि तर्पयामि नमः। ओम नमो भगवते वासुदेवाय। ओम श्रीं ह्रीं श्रीं ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः। श्री भुवनेश्वरी महालक्ष्मी सहित श्री महाविष्णु श्रीपादिकां पूजयामि तर्पयामि नमः। ओम ह्रीं ओम नमः शिवाय सांब परमेश्वरा श्रीपादिकां पूजयामि तर्पयामि नमः। क एलहरें असकलहरें सकलहरें ललिताचित्पूजां समर्पयामि। ऐं ह्रीं श्रीं हमां सौः अनिमा सिद्ध्ये श्रीपादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः लघिमा सिद्ध्ये श्रीपादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः महिमा सिद्ध्ये श्रीपादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः ईसत्व सिद्ध्ये श्रीपादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः वसित्व सिद्ध्ये श्रीपादुकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः प्राकाम सिद्धे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः भुक्ति सिद्धे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः इच्छा सिद्धे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः प्राप्ति सिद्धे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वकाम सिद्धे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः ब्राह्मी मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः महेश्वरी मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः कौमारी मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः वैष्णवी मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः वाराही मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः माहेन्द्री मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः चामुण्डा मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः महालक्ष्मी मात्रे श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वसंक्षोभिनी मुद्रा देवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वविद्राविनी मुद्रा देवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वाकर्षणी मुद्रा देवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्ववशङ्करी मुद्रा देवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वोन्मादिनी मुद्रा देवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वमहाकुशा देवी मुद्रां श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हमां सौः सर्वकेचरी देवी
सर्वकेचरे मुद्रा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ममां सौः। सर्वबीजा देव्यै मुद्रा सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ममां सौः। सर्वयोनिये देव्यै मुद्रा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ममां सौः। सर्वत्रिकाण्डा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ममां सौः। ये ता प्रकटयोगिन्यः त्रैलोक्यमोहनचक्रे समुद्रा सस्या सायुधा सस्त्या सवाहना सप्रवरा सर्वोच्चरे संपूजिता संतर्पिता संतुष्टा संक्रमः। ऐं ह्रीं श्रीं ममां सौः। त्रिपुरा चक्रेश्वरी सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं मुद्रां सर्वसंक्षोभिनी मुद्रां प्रदर्शयामि शब्दमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ऐं क्लीं सौः। कामाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। बुद्ध्याकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। अहङ्काराकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। शब्दाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। स्पर्शाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। रूपाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। रसाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। गन्धाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। चित्ताकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। धैर्यकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। नामाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। बीजाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। आत्माकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। अमृताकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। शरीराकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। एताः गुप्तयोगिन्यः सर्वाः सप्रपूरकचक्रे समुद्रा सस्या सायुधा सस्या सवाहना सप्रवरा सर्वोच्चरे संपूजिता संतर्पिता संतुष्टा संक्रमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। त्रिपुरेश्वरी चक्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं द्रीं सर्वविद्राग्नि मुद्रां प्रदर्शयामि स्पर्शमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गाङ्कुशा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गाङ्कुशा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं ह्रीं क्लीं सौः। अनङ्गमेखला देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गमदनादरा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गमदनादरा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गरेखा देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गवेगिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। अनङ्गमालिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। एताः गुप्ततरयोगिन्यः सर्वसंक्षोभनचक्रे समुद्रा सस्या सायुधा सस्त्या सवाहना सप्रवरा सर्वोच्चरे संपूजिता संतर्पिता संतुष्टा संक्रमः। ऐं ह्रीं श्रीं ह्रीं क्लीं सौः। त्रिपुरसुन्दरी चक्रेश्वरी सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं क्लीं सर्वाकर्षणी मुद्रां प्रदर्शयामि आकर्षणमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वसंक्षोभिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वविद्राग्नि देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वाकर्षणी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वाह्लादिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वसम्मोहिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वस्तम्भिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वजृम्भिनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वशङ्करी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ऐं क्लीं सौः। सर्वरञ्जनी देव्यै सुपादिकां पूजयामि तर्पयामि नमः। ऐं
ऐं ह्रीं श्रीं हैं क्लीं ह्सौः सर्वोन्मादिनी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः सर्वार्थसाधिन्ये श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः सर्वसम्पत्पूर्णे देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः सर्वमन्त्रमयी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः सर्वधनरक्षाकरे देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः एता सम्प्रदाययोगिन्यः सर्वसौभाग्यदायकचक्रे समुद्रासुद्यासायदासस्त्या सवाहना सप्रवरा सर्वोपचारे सम्पूजिता सन्दर्पिता सन्तुष्टा सद्रमः। ऐं ह्रीं श्रीं हैं क्लीं ह्सौः त्रिपुरवासिनी चक्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ब्लूं सर्वशङ्करी मुद्रां प्रदर्शयामि रसमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं हसैं हस्क्लरीं हससौः सर्वसिद्धिप्रददेव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं क्लीं हसौः सर्वसम्प्रतिप्रदा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वभयङ्करी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वमङ्गलकारिणी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वकामप्रदा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वदुःखविमोचिनी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वमुक्तिप्रशमनी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वविघ्ननिवारिणी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वाङ्गसुन्दरी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सर्वसौभाग्यदायिनी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः एता कुलोत्तीर्णयोगिन्यः सर्वार्थसाधकचक्रे समुद्रासुस्त्या सायदासस्त्या सवाहना सप्रवरा सर्वोपचारे सम्पूजिता सन्दर्पिता सन्तुष्टा सन्तनमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः त्रिपुरा श्रीचक्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सः सर्वोन्मादिनी मुद्रां प्रदर्शयामि गन्धमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वज्ञा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वशक्ति देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वेश्वरप्रदा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वज्ञानमयी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वव्याधिविनाशिनी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वाधारस्वरूप देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वपापहरा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वानन्दमयी देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वरक्षाकरस्वरूपे देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं सर्वेश्वरफलप्रदा देव्यै श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं एता निगर्भयोगिन्यः सर्वसंक्षोभनदायिके चक्रे समुद्रासुस्त्या सायदासस्त्या सवाहना सप्रवरा सर्वोपचारे सम्पूजिता सन्दर्पिता सन्तुष्टा सन्तनमः। ऐं ह्रीं श्रीं ह्रीं क्लीं क्लीं त्रिपुरमालिनी चक्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं क्रों सर्वमहापुरुषामुद्रां प्रदर्शयामि क्रोधमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः आम् इम् ऐं ॐ ॐ ॐ ॐ अरुं अरुं ऐं ऐं ॐ अं अर्ब्लूं वस्नि वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः तं खं गं गं ज्ञं कलह्रीं कामेश्वरी वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः चं चं जं जं निब्लीं मोदिनी वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः टं ठं डं डं नं यूं विमला वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः तं ठं डं डं नं यूं अरुणा वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः पं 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 मं असलभ्यों जैनी वाग्देवता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं ह्रीं श्रीं सौः यं रं लं वं
जमरयों सर्वेश्वरी वाग्देवता सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सौः सं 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 हं लं चं क्ष्मीं कौलिनी वाग्देवता सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सौः एताः रहस्ययोगिनः सर्वरोगहरचक्रे समुद्रासस्त्या सायदासस्त्या सवाहना सप्रवरा सर्वोपचारे संपूजिता संदर्पिता संतुष्टा सन्तु नमः। ऐं ह्रीं श्रीं सौः त्रिपुरसिद्धा चक्रेश्वरी सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हस्तक्रें सर्वकेचरी मुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं द्रां द्रीं क्लीं ब्लूं सः सर्वजृम्भणेभ्यो भानेभ्यो नमः। ऐं ह्रीं श्रीं दं दं द सर्व सम्मोहनाय धनुषे नमः। धनुशक्ति सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं आं ह्रीं सर्ववशीकरणाय पासाय नमः। पाशशक्ति सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं क्रों क्रों सर्वस्तम्भनाय अंकुशाय नमः। अंकुशशक्ति सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हससौः क एलहरे वामरजोगुण इच्छाशक्ति कामेश्वरी सुपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हससौः सकलह्रीं ज्येष्ठा सत्त्वगुण ज्ञानशक्ति वज्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः सकलह्रीं रौद्री तयोगुण प्रिया शक्ति भगमालिनी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हससौः क एलहरीं असकलहरीं सकलहरीं इच्छा ज्ञान क्रिया शक्ति महादेवी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हससौः एताः रहस्ययोगिन्यः सर्वसिद्धिप्रदचक्रे समुद्रासस्त्या सायदासस्त्या सवाहना सप्रवरा सर्वोपचारे संपूजिता संदर्पिता संतुष्टा सन्तु नमः। ऐं ह्रीं श्रीं हसैं हस्क्लीं हसौः त्रिपुराम्बा चक्रेश्वरी श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं हसौः असौः सर्वबीजमुद्रां प्रदर्शयामि शिवमुद्रां प्रदर्शयामि। ऐं ह्रीं श्रीं क एलहरीं असकलहरीं सकलहरीं ललिता श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं एषा परापरातिरहस्ययोगिन्यः सर्वानन्दमयचक्रे समुद्रासस्त्या सायदासस्त्या सवाहना सप्रवरा सर्वोपचारे संपूजिता संदर्पिता सन्तु नमः। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं श्री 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 सहस्राक्षी राजराजेश्वरी ब्रह्म विद्या ललिता महात्रिपुरसुन्दरी परभट्टारकाम्बा श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं श्री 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 सहस्राक्षी राजराजेश्वरी ब्रह्म विद्या ललिता महात्रिपुरसुन्दरी परभट्टारकाम्बा श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं श्री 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 सहस्राक्षी राजराजेश्वरी ब्रह्म विद्या ललिता महात्रिपुरसुन्दरी परभट्टारकाम्बा श्रीपादिकां पूजयामि तर्पयामि नमः। ऐं ह्रीं श्रीं सर्वयोनिमुद्रां प्रदर्श्यामि लमित्यादि पञ्चपूजां कुर्यात्। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं लं पुरुद्यात्मने सत्सङ्गगन्धं समर्पयामि। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं हम आकाशात्मने इन्द्रियनिग्रहं पुष्पम् समर्पयामि। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं यं वायात्मने षड्वर्गविसर्जनं षड्वर्गविसर्जनधूपमाध्यापयामि। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं रं वह्यात्मने चित्कलानन्ददीपं दर्शयामि। ऐं ह्रीं श्रीं कैलहरीं हस्तलहरीं सकलहरीं ॐ अमृतात्मने शिवशक्तिसामरस्यं नैवेद्यम्।
भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरं देव सहित प्रसुगा अमृतमस्तु अमृतोपस्तरणमसि सत्यं त्वरितेन प्रशिञ्चामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये अमृतपानीयं समर्पयामि श्री सहस्राक्षे राजराजेश्वरी ब्रह्म विद्या ललिता महात्रिपुरसुंदरी परभट्टारिकाम्बा प्रीत्यर्थं नैवेद्यं निवेदयामि नैवेद्य निरन्तरोत्तरोपशं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्धाचमयं समर्पयामि सत्यं त्वरितेन प्रशिञ्चामि उत्तरोपशं समर्पयामि ऐं ह्रीं श्रीं कैलहरीं हसकलरीं सकलरीं समकालात्मने मनोलय आनंद कर्पूर नीराजनम लक्ष्मी क्षीरराजतनयां श्रीरंगदामेश्वरीं तातीभूतसंसदेतु वनितां लोकैकदीपां पुराक्षेमं मन्तकराक्षलक्षविभवं गङ्गेन्द्र गङ्गाधरं राम त्रैलोक्यकुटुम्बिनीं वरसुदां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीं मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी सुप्रसन्नां मम सर्वदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते आनन्दकर्पूर नीराजनं समर्पयामि नीराजनानन्तरं सिद्धाचमयं समर्पयामि त्रिकोण वृत्त चतुरस्र बलिमण्डलाय नमः बलिमण्डलपात्राय नमः ऐं ग्लोकारायै नमः इमं बलिहरामि मन्त्रिण्ये नमः इमं बलिहरामि क्षेत्रपालाय नमः इमं बलिहरामि ओम ह्रीं सर्वविघ्नकृभ्यो सर्वभूतेभ्यो हुं स्वाहा त एलहरीं असकलहरीं सकलहरीं नमः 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 मंत्रहीनं क्रियाहीनं भक्तिहीनं यत्पूजितं मया देवी परिपूर्णं तदस्तुते अनया मया कृतज्ञानावाहनादि षोडश श्रीचक्र नवर्ण पूजा सर्वं श्री ललिता देवी सुंदर पादारविन्दार्पणमस्तु श्री गुरार्पणमस्तु श्री गुरुचरणार्पणमस्तु लोका समस्ता सुखिनो भवन्तु तदास्तु पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति।